एकादश स्कंदः अथ प्रथमोऽध्यायः फर्स्ट चैप्टर फर्स्ट श्लोक श्री बादरायणिर्वाच कृत्वा दैत्यवदं कृष्णः स रामो यदुर्वृतः भुवोऽवतारयद्भारं जविष्टं जनयन् कलिम् एको पिता सुबहु पाण्डुसुता सपत्नीः दुर्यूतहेलनकचग्रहणादिभिस्तान् कृत्वा निमित्तमितरेतरतः समेतान् हत्वा नृपानिरहरक्षितिभारमीशः भूभारराजपृतनाय दुभिर्निरस्य गुप्तैः स्वबाहुभिरचिन्तयदप्रमेयः मन्येव नेदनुगतोऽप्यगतं हि भारम् यद्यादवं कुलमहो विशह्यमास्ते नैवान्यतः परिभवोऽस्य भवेत् कथञ्चित् मत्संश्रयस्य विभवो न हनस्य नित्यम् अन्तःकलिं यदुकुलस्य विधाय वेणुस्तम्भस्य वह्निमिव शान्तिम् उपैनिधाम नैवान्यतः परिभवस्य भवेत् कथञ्चित् मत्संश्रयस्य विभवो न हनस्य नित्यम् अन्धःकलिं यदुकुलस्य विधाय
एवं व्यवसितो राजन् सत्यसङ्कल्प ईश्वरः एवं व्यवसितो राजन् सत्यसङ्कल्प ईश्वरः एवं व्यवसितो राजन् सत्यसङ्कल्प ईश्वरः शापव्याजेन विप्राणां सञ्जग्रे स्वकुलं विभुः शापव्याजेन विप्राणां सञ्जग्रे स्वकुलं विभुः शापव्याजेन विप्राणां सञ्जग्रे स्वकुलं विभुः एवं व्यवसितो राजन् सत्यसङ्कल्प ईश्वरः शापव्याजेन विप्राणां सञ्जग्रे स्वकुलं विभुः स्वमूर्त्यालोकलावण्यनिर्मुक्त्यालोचनं नृणाम् गीर्भिस्ता स्मरतां चित्तं पदैस्तान् ईक्षतां क्रियाः आचिद्य कीर्तिं शुश्लोकां वितत्य ह्यञ्जसानुकौ तमोनया तरिष्यन्ति त्यगात् स्वं पदमीश्वरः राजोवाच ब्रह्मण्यानावदान्यानां नित्यं वृद्धोपसेविनाम् विप्रशापः कथमभूते वृष्टीनां कृष्णचेतसाम् यन्निमित्तः स वै शापो यादृशो द्विजसत्तमा कथमेकात्मना भेदये तत्सर्वं वदस्व मे श्रीशुक उवाच बिभ्रद्वपुः सकलसुन्दरसन्निवेशम् कर्माचरन् भुवि सुमङ्गलमाप्तकामः आस्ताय धाम रममाण उदार कीर्तिः तमर्तुमैच्छत कुलं स्थितकृत्यशेषः
संहर्तुमैच्छलकुलमस्थितगद्यशेषः संहर्तुमैच्छलकुलमस्थितगद्यशेषः श्रीशुक उवाच बिभ्रत्वमौ सकलसुन्दरसन्निवेशम् कर्माचरम् भुवि सुमङ्गलमाप्तकामः आस्थाय धामरममान उदारकीर्तिः संहर्तुमैच्छलकुलमस्थितगद्यशेषः कर्माणि पुण्यनिवहानि सुमङ्गलानि कर्माणि पुण्यनिवहानि सुमङ्गलानि कर्माणि पुण्यनिवहानि सुमङ्गलानि गायज्जगत्कलिमलापहराणि कृत्वा गायज्जगत्कलिमलापहराणि कृत्वा गायज्जगत्कलिमलापहराणि कृत्वा कालात्मना निवसता यदुदेवगेः कालात्मना निवसता यदुदेवगेः कालात्मना निवसता यदुदेवगेः पिण्डारकं समगमन्मुनयो निसृष्टाः पिण्डारकं समगमन्मुनयो निसृष्टाः पिण्डारकं समगमन्मुनयो निसृष्टाः कर्माणि पुण्यनिवहानि सुमङ्गलानि गायज्जगत्कलिमलापहराणि कृत्वा कालात्मना निवसता यदुदेवगेः पिण्डारकं समगमन्मुनयो निसृष्टाः विश्वामित्रोऽसि तत्कण्वो दुर्वासा भृगुरङ्गिराः कश्यपो वामदेवोऽत्रिर्वसिष्ठो नारदादयः विश्वामित्रोऽसि तत्कण्वो दुर्वासा भृगुरङ्गिराः कश्यपो वामदेवोऽत्रिर्वसिष्ठो नारदादयः क्रीडन्तः तानुपव्रज्य कुमाराय दुनन्दनाः उपसङ्गृह्य पप्रच्युः अविनीता विनीतवत् क्रीडन्तः तानुपव्रज्य कुमाराय दुनन्दनाः उपसङ्गृह्य पप्रच्युः अविनीता विनीतवत् ते वेषयित्वा स्त्रीवेषैः साम्बं जाम्बवती सुतम् एषा पृच्छति वो विप्रान्तर्वत्यसि क्षणा द्रष्टुं विलज्जति साक्षात् प्रभृता मोघदर्शनाः प्रसोष्यन्ति पुत्रकामा किं स्वित् सज्जन इष्यति प्रष्टुं विलज्जति साक्षात् प्रभृता मोघदर्शनाः प्रसोष्यन्ति पुत्रकामा किं स्वित् सज्जन इष्यति एवं प्रलब्धा मुनयः तानूचुः कुपिता नृप
एवं प्रलब्धा मुनयः तानुचुक्तुपितामृता एवं प्रलब्धा मुनयः तानुचुक्तुपितामृता जनयिष्यति वो मन्दामुसलं कुलनाशनम् जनयिष्यति वो मन्दामुसलं कुलनाशनम् जनयिष्यति वो मन्दामुसलं कुलनाशनम् एवं प्रलब्धा मुनयः तानुचुक्तुपितामृता जनयिष्यति वो मन्दामुसलं कुलनाशनम् तच्छ्रुत्वा तेति सन्त्रस्ता विमोच्य सहसोदरम् साम्बस्य ददृशुस्तस्मिन्मुसलं खल्वयस्मयम् साम्बस्य ददृशुस्तस्मिन्मुसलं खल्वयस्मयम् तच्छ्रुत्वातेति सन्त्रस्ता विमुच्य सहसोदरम् साम्बस्य ददृशुस्तस्मिन्मुसलं खल्वयस्मयम् किं कृतं मन्दभाग्यैर्नः किं वदिष्यन्ति नो जनाः किं वदिष्यन्ति नो जनाः किं कृतं मन्दभाग्येन किं वदिष्यन्ति नो जनाः इति विह्वलिता गेहानादाय मुसलं ययुः किं कृतं मन्दभाग्येन किं वदिष्यन्ति नो जनाः इति विह्वलिता गेहानादाय मुसलं ययुः तच्चोपनीय सदसि परिम्लानमुखः श्रियः राज्ञ आवेदया चक्रुः सर्वयादव सन्निधौ तच्चोपनीय सदसि परिम्लानमुखः श्रियः कृत्वा मोघं विप्रशापं दृष्ट्वा च मुसलं नृप विस्मिता भयसन्त्रस्ता बभूवुर्द्वारकौकसः श्रुत्वा मुखं विप्रशापं दृष्ट्वा मुसलं नृपा विस्मिता भयसन्त्रस्ता बभूवुर्द्वारकौकसः तच्छूर्णयित्वा मुसलं यदुराजस्य आहुकः समुद्रसलिले प्रास्यल्लोहं चास्यावशेषितम् तच्चोर्णयित्वा समुद्रसलिले प्रास्यल्लोहं चास्यावशेषितम् कश्चिन्मत्स्योग्रसीलोहं चूर्णानि तरणैस्ततः उह्यमानानि वेलायां लग्नान्यासन् किलैरकाः कश्चिन्मत्स्योग्रसीलोहं चूर्णानि तरणैस्ततः मत्स्यो गृहीतो मत्सख्यैः जालेनान्ये सहार्णवे
तस्योदरगतं लोहं सशल्ये लुब्धकोकरोत् मत्स्यो भगवान् यात सर्वार्थ ईश्वरोऽपि तदन्यथा कर्तुं नैच्छद्दि प्रशापं कालरूप्यं वमोदत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादशस्कन्धे प्रथमोऽध्यायः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादशस्कन्धे प्रथमोऽध्यायः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादशस्कन्धे प्रथमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा